सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कस्मिंश्चित् ग्रामे कश्चन वणिक् निवसति स्म। सः अत्यन्तं चतुरः। कदाचित् सः गृहे उपविश्य नाणकानि गणयन् आसीत्। तदा एव मार्गे गच्छन् कश्चन चोरः तत् दृष्टवान्। सः मनसि एव चिन्तितवान् यत् एतस्य वणिजः समीपे बहु धनमस्ति। अद्य रात्रौ मया एतस्मात् गृहात् एव चोरणीयम् इति। मार्गे स्थित्वा चिन्तयन्तं चोरम् अकस्मात् वणिक् अपि दृष्टवान्। तस्य मनसि संशयः उत्पन्नः। एषः मनुष्यः चोरः एव स्यात्। अद्य रात्रौ एषः मम गृहमेव आगच्छति इति दृढं निश्चित्य सः पत्नीम् आहूय शनैः उक्तवान्, भवती अद्य रात्रौ उच्चस्वरेण मां, भवान् धनं सर्वं कुत्र स्थापितवान् अस्ति? नगरे इदानीं चोरभीतिः वर्धमाना अस्ति इति वदतु इति। ततः वणिक् एकस्मिन् घटे कांश्चित् वृश्चिकान् स्थापयित्वा घटस्य मुखं वस्त्रेण पिधाय घटं गृहस्य पार्श्वे विद्यमानस्य निम्बवृक्षस्य शाखानां मध्ये स्थापितवान्। रात्रिः जाता। वणिक् भोजनादिकं समाप्य शयनम् अकरोत्। तावता सः चोरः चौर्यं कर्तुं तत् गृहसमीपम् आगत्य बहिः आत्मानं गोपयित्वा स्थितवान्। किञ्चित् कालानन्तरं वणिजः पत्नी उच्चस्वरेण तं, भोः, भवान् धनं सर्वं कुत्र स्थापितवान् अस्ति? अहं तु भीता अस्मि। प्रतिदिनं चौर्यवार्ता श्रूयते। नगरे चोरभीतिः अधिका जाता अस्ति इति उक्तवती। तदा वणिक्, प्रिये, मास्तु किञ्चिदपि भयम्। अस्माकं धनं सुरक्षितमस्ति। चोरः आगच्छति चेत् सः गृहे किमपि न प्राप्नोति। यतः अहं धनं सर्वं घटे संस्थाप्य तं घटं निम्बवृक्षस्य उपरि स्थापितवान् अस्मि। भवती निश्चिन्ता भवतु इति उक्तवान्। गृहात् बहिः स्थितः चोरः तयोः सम्भाषणं पूर्णं श्रुतवान्। सः मनसि एव चिन्तितवान्, एषः वणिक् बुद्धिमान् अस्ति। गृहात् बहिः धनं गोपितवान् अस्ति। किन्तु अहं तदपेक्षया बुद्धिमान् अस्मि। सर्वं चोरयामि इति। सः झटिति ततः निम्बवृक्षसमीपं गतवान्। वृक्षम् आरुह्य शाखानां मध्ये स्थितस्य घटस्य आवरणं निष्कासितवान्। अन्तः हस्तं प्रसारितवान् च। अनुक्षणमेव तत्रत्याः वृक्षिकाः तम् अदशन्। सः उच्चैः विलपन् अधः पतित्वा ततः पलायनं कृतवान्।